सम्भाषणसन्देशः 2015 मार्च् मासः बालमोदिनी मूर्खाः शुकाः। कस्मिंश्चित् वने कश्चन साधुः वसति स्म। सः स्वस्य कुटीरे कांश्चन शुकान् पालितवान् आसीत्। सः तेषां रक्षणार्थं तान् पाठितवान् आसीत्। यदा यः कोऽपि दृश्येत तदा भवद्भिः व्याधः आगच्छति, जालं प्रसारयति, किन्तु वयं न गच्छेम इति वक्तव्यम् इति। यः केऽपि दृष्टः चेदपि ते शुकाः सर्वदा एतानि एव वाक्यानि वदन्ति स्म। एकदा साधुः भिक्षाटनार्थम् अन्यं ग्रामं गतवान्। तदा तेन मार्गेण गच्छन् कश्चन व्याधः वृक्षे उपविष्टवान्। तान् शुकान् दृष्टवान्। तस्य मनसि आशा उत्पन्ना, एते शुकाः गृहीतव्याः इति। सः यदा वृक्षस्य समीपम् आगतः तदा सर्वे शुकाः युगपत् गानम् आरब्धवन्तः। व्याधः आगच्छति, जालं प्रसारयति, किन्तु वयं न गच्छेम इति। एतत् श्रुत्वा व्याधः आश्चर्यसमन्वितः जातः। सः कदापि एतादृशान् शुकान् न दृष्टवान् आसीत्। एते शुकाः प्रशिक्षिताः, एतेषां ग्रहणं न सुकरम् इति चिन्तयन् सः व्याधः तत्रैव वृक्षस्य अधः उपविष्टवान्। फलप्राप्त्याशा अल्पा अपि नास्ति चेदपि झटिति प्रतिगन्तुम् अनिच्छन् सः तत्रैव जालं प्रसार्य बीजपूरफलस्य कांश्चन खण्डान् जालस्य उपरि संस्थाप्य, कोऽपि एकः वा मूर्खः शुकः फलस्य आशया जाले पतेत् चेदपि मम सौभाग्यमेव इति चिन्तयन् तत्रैव शयानः निद्रावशम् अगच्छत्। किञ्चित् समयानन्तरं व्याधस्य जागरणम् अभवत्। सर्वे शुकाः पूर्ववत् व्याधः आगच्छति, जालं प्रसारयति, किन्तु वयं जालदिशि न गच्छेम इति गायन्तः आसन्। व्याधः नेत्रे उन्मील्य अपश्यत्। सर्वे शुकाः जाले एव पतित्वा गायन्तः आसन्। तेषां मूर्खतां दृष्ट्वा हसन् व्याधः जालसहिततया सर्वान् शुकान् नीतवान्।